श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 15 सर्गः। बृहस्पतेस्तुल्यमतेर्वचस्तत् निशम्य यत्नेन विभीषणस्य ततो महात्मा वचनं बभाषे तत्रेन्द्रजित् नैरृतयोधमुख्यः। किं नाम ते तात कनिष्ठवाक्यम् अनर्थकं चैव सुभीतवच्च अस्मिन् कुले योऽपि भवेन्न जातः सोऽपीदृशं नैव वदेन्न कुर्यात्। सत्त्वेन वीर्येण पराक्रमेण शौर्येण धैर्येण च तेजसा च एकः कुलेऽस्मिन् पुरुषो विमुक्तः विभीषणस्तात कनिष्ठ एषः। किं नाम तौ राक्षस राजपुत्रौ अस्माकमेकेन हि राक्षसेन सुप्राकृतेनापि रणे निहन्तुं शक्यौ कुतो भीषयसे स्म भीरो। त्रिलोकनाथो ननु देवराजः शक्रो मया भूमितले निविष्टः भयार्दिताश्चापि दिशः प्रपन्नाः सर्वे तथा देवगणाः समग्राः। ऐरावतो विस्वरमुन्नदन्सः निपातितो भूमितले मया तु विकृष्य दन्तौ तु मया प्रसह्य वित्रासिता देवगणाः समग्राः। सोऽहं सुराणामपि दर्पहन्ता दैत्योत्तमानामपि शोकदाता कथं नरेन्द्रात्मजयोर्न शक्तः मनुष्ययोः प्राकृतयोः सुवीर्यः। अथेन्द्रकल्पस्य दुरासदस्य महौजसः तद्वचनं निशम्य ततो महार्थं वचनं बभाषे विभीषणः शस्त्रभृतां वरिष्ठः। न तात मन्त्रे तव निश्चयोऽस्ति बालस्त्वमद्याप्यविपक्वबुद्धिः तस्मात् त्वया ह्यात्मविनाशनाय वचोऽर्थहीनं बहुविप्रलप्तम्। पुत्रप्रवादेन तु रावणस्य त्वमिन्द्रजिन्मित्रमुखोऽसि शत्रुः यस्येदृशं राघवतो विनाशं निशम्य मोहादनुमन्यसे त्वम्। त्वमेव वध्यश्च सुदुर्मतिश्च स चापि वध्यो य इहानयत्वाम् बालं दृढं साहसिकं च योद्य प्रावेशयन्मन्त्रकृतां समीपम्। मूढः प्रगल्भो विनयोपपन्नः तीक्ष्णस्वभावोऽल्पमतिर्दुरात्मा मूर्खस्त्वमत्यन्तसुदुर्मतिश्च त्वमिन्द्रजिद्बालतया ब्रवीषि। को ब्रह्मदण्डप्रतिमप्रकाशान्
अर्चिष्मतः कालनिकाशरूपान् सहेतबाणान् यमदण्डकल्पान् समक्षमुक्तान् युधि राघवेण धनानि रत्नानि विभूषणानि वासांसि दिव्यानि मणींश्च चित्रान् सीतां च रामाय निवेद्य देवीं वसेम राजन् इह वीतशोकाः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 15 सर्गः।